नमो नमः। नमस्सर्वेभ्यः नमांसि भूयांसि। साहित्य अकादमी पक्षतः समर्प्यमाणः आन्तर्जालिक साहित्य व्याख्यानमाला अंतर्गतः कार्यक्रमाय स्वागतम्। हे विश्वबन्धुजनाः, अद्य वयं सर्वे द्रक्ष्यामः संस्कृतभाषायां परिचर्चा। अस्याः परिचर्चायाः विषयः भारतीय भाषान्तर प्रोन्नतौ संस्कृतस्य भूमिका। अस्मिन् कार्यक्रमे त्रयः संस्कृत साहित्यकाराः सन्ति। ते एव श्रीमान् बलराम शुक्ल महोदयः, श्रीमान् महेश दत्त शर्मा महाभागः, श्रीमान् मुरली मनोहर पाठक महाभागः च। यदा वयं सर्वे जानीमः यत् भारतदेशः नवद्वीप समञ्चितं नानाचार विचाराढ्यं नानाजाति समन्वितं च इति कथने न काचित् विप्रतिपत्तिः। वयं सर्वे जानीमः यत् भाषासु मुख्या मधुरा गीर्वाण भारती संस्कृतं विश्वस्य सर्वभाषाणां जननी इति। यथा स्वजातेर्जीवनेनैव स्वभाषा जीवति ध्रुवम्, मृता यदि भवेत् जातिर्भाषा सापि मृता भवेत्। अनेन कारणेन यदि भारतदेशः विश्वेस्मिन् प्राचीनकालादारभ्य आधुनिककालपर्यन्तं विराजते चेत् अस्य मूलकारणं संस्कृतभाषा एवं इति कथने नाथशैलेश। संस्कृतेस्तु विकासाय जातेरुज्जीवनाय वा सन्धानैकमत्यस्य च कल्पते संस्कृतं नृणाम्। अस्मिन् कार्यक्रमे प्रप्रथमः श्रीमान् बलराम शुक्ल महाभागः। हिंदी संस्कृत पारसी भाषासु निपुणः अयं बलराम शुक्ल महोदयः परिवाहः, कविता पुत्रिका जातिः, लघु संदेशम् इत्याख्यानि त्रीणि संस्कृत काव्यानि प्रकाशितानि। एतद् अतिरिक्तेन अनेन भारतीय एवं पाश्चात्य वाक्यार्थ सिद्धान्तम्, आधुनिक संस्कृत साहित्य संचयनम् इत्याख्यं पुस्तकद्वयं प्रकाशितम्। संस्कृत भाषायाः अनवर्त सेवा कारणेन नायक पुरस्कारैः सम्मानितः अयं महाभागः भारतस्य राष्ट्रपतिना एषा ब्रह्मर्षि बादरायण सम्मानेन, उत्तर प्रदेश संस्कृत संस्थानेन च कालिदास सम्मानेन च सभाजितः। साम्प्रतम् अयं महाभागः दिल्ली विश्वविद्यालयस्य संस्कृत विभागे सहायक आचार्य पदे वर्तते। इदानीं प्रार्थयाम्यहं परिचर्चा भाषणं कुरु श्रीमान् बलराम शुक्ल महोदय। धन्यवादाः अस्माकं परिचयार्थं। देवीं वाचमजनयन्त देवाः तां विश्वरूपाः पशवो वदन्ति, सा नो मन्द्रेशमूर्जं दुहाना धेनुर्वागस्मानुवसुष्टुतैतु वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृतिः परम्। अत्र परिचर्चायाम् उपस्थितः अस्माकम् आचार्यकल्पाः श्रीमन्तः आचार्याः पाठकवर्याः, अस्माकं विद्यावयोवृद्धाः डॉक्टर महेश दत्त शर्मा महाभागाः, कार्यक्रमस्य संचालकाः श्रीमन्तः बाबू महोदयाः, अथ च सर्वेपि अन्तर्जालमाध्यमेन अस्माकं शुश्रूषवः, विद्वांसः, सामाजिकाः, रसिकाश्च। भारतीय भाषान्तराणां विविधभाषाणां प्रोन्नतौ संस्कृतस्य का भूमिका भवितुमर्हति इति विषये अस्माभिः किञ्चित् उच्यते। बन्धवः प्राचीनकालादेव भारते भाषायाः वैविध्यमासीत्। यथा वयम् अथर्ववेदे पश्यामः, बिभ्रति जनं बहुधा विवाचसं नानाधर्माणं पृथिवी यथौकसं। पृथिवी नानाधर्माणं बहु विवाचसं जनं बिभ्रति। तत्र यथा यदि वयं पश्यामः सम्यक्तया भारतस्य भाषेतिहासं, तर्हि भाषायाः द्विधा गतिः आसीत् अस्ति च भारतदेशे। एकं भाषायाः एकं स्थिरं रूपम् आसीत्, एकं च गतिमद् रूपम् आसीत्। एकं स्टैटिक् आसीत्, अथ च एकं निरन्तरं मोबाइल निरन्तरं प्रचलितम् आसीत्। संस्कृत भाषायाः यत् स्थिरं रूपम्, एतत्
बहुभाषिके कस्मिंश्चिदपि समाजे एतस्य आवश्यकत्वं भवत्येव। एकं लिंगुआ फ्रेंका, एकं योजकरूपेण भाषा भवेदेव। सा च भाषा सहस्राब्देभ्यः संस्कृतमेवासीत्। यद्यपि प्रतिप्रान्तं प्रतिजनपदं भाषा भिद्यते भारतेषु, भारतस्य एषा वस्तुतः समृद्धिः। परन्तु यदि परस्परं जनपदस्य भाषाभाषिणः परस्परं मनोभावान् सम्यक्तया न जानीयुः, तदा किञ्चित् सम्प्रेषणाभावः, कम्युनिकेशन गैप भवेदेव। तत् न भवेत् भारते इति कृते संस्कृतं बद्धपरिकरम् अतिष्ठत् सहस्रेभ्यः वर्षेभ्यः, सहस्राधिकेभ्यः वर्षेभ्यः। अतः एव भारतीयतायाः, भारतीय संस्कृतेः समतया आविन्ध्य हिमाचलं, हिमालयात् केरल प्रभृति केरलपर्यन्तम् एकस्याः संस्कृतेः प्रसारः यत् समजनि तत् संस्कृतस्यैव कारणादासीत्। संस्कृतं च तत्र सूत्ररूपेण सर्वान् बध्नाति स्म। अथ च संप्रेषण विहीनतायाः निरासं करोति स्म। तत् योजकरूपेण संस्कृतभाषा यद्यपि आसीत्, संस्कृतभाषा तदापि यदा जनभाषा आसीत् तस्मादनन्तरमपि सहस्राधिकवर्षेभ्यः प्राकृतभाषाणां सर्वासां पोषकरूपेण आसीदेव। प्राकृतभाषाणां यानि अपि व्याकरणानि प्रणीतानि, यानि यदपि तत्र शास्त्रज्ञानं सञ्जातं तत् संस्कृतमाध्यमेनैव गतं। संस्कृतभाषा न केवलं प्राकृतस्य अपभ्रंशस्य अपितु आधुनिक समयेपि आधुनिकभाषाणामपि तथैव पोषणं करोति यथा सा सहस्राधिकेभ्यः वर्षेभ्यः करोति। अथ च संस्कृतप्राकृतयोर्मध्ये एकं गतिमद्रूपं भाषायाः आसीत्, यां प्राकृतमिति वयं कथयामः। तर्हि संस्कृतम् अथ च प्राकृतं सहस्रेभ्यः वर्षेभ्यः यदि वयं पश्यामः तर्हि एतयोः परस्परोपग्राहित्वं दृश्यते। अष्टमशतके कश्चन महाकविः प्राकृतस्य वाक्पतिराजः, तस्य ग्रन्थः गौडवधः, सः अत्यन्तं समीचीनतया, सामान्यतया जनाः एवं डाइकोटमी एवं विभेदं कुर्वन्ति यत् संस्कृतभाषा केषाञ्चन उत्तमजनानां भाषा आसीत्, प्राकृतभाषा निम्नजनानाम् अधमजनानां भाषा, एवं वस्तुतः नासीत्, परस्परोपग्राहित्वं दृश्यते। तर्हि गौडवधे कथयति वाक्पतिराजः, उम्मिल्लैलायण्णं पययच्छायाय सक्कयवयाणं संस्कृतवचसां प्राकृतच्छायया लावण्यम् उन्मीलति। अथ च सक्कय सक्कारुक्करिसणेन पययस्य विपहावो प्राकृतस्यापि प्रभावः संस्कृत संस्कारोत्कर्षणेन प्रवर्धते। तर्हि भारते प्रान्तीय भाषाणां, आर्यभाषाणां, द्रविडभाषाणां पारस्परिकता, परस्परोपग्राहित्वं यदासीत् तत् पूर्वतनकालादेव आसीत्। अथ च तर्हि एतद् वस्तुतः इतिहासः हिंदी भाषां अरबी फारसी अथवा आङ्ग्लभाषै अस्माकं संविधानेन अपि संस्कृत तत्सम शब्द परिपूरितायाः एव हिंदी भाषायाः राजभाषत्वम् उद्घोषितमस्ति। संविधानस्य सम्मतं संविधानकर्तॄणाम् एषा मनीषा आसीत् यत् यदा हिंदी भाषा यद्यपि योजकभाषात्वेन वर्तते भारतस्य भवितुं शक्यते, परन्तु एषा योजकत्वं निर्वोढुं तदैव शक्नोति यदा एषा संस्कृत तत्सम शब्दैः परिपूरिता भविष्यति। तत्र किं कारणं? तत्र कारणं यत् ये तत्सम शब्दाः भवन्ति ते सर्वासु अपि प्रान्तीय भाषासु समानाः एव सन्ति। अस्माकं दाक्षिणात्यमित्राणि यदा वयं हिंदी भाषां उर्दू फारसी भाषायाः शब्दैः परिपूरितां कृत्वा वदामः लिखामः वा तदा ते कथयन्ति यत् एषा हिंदी अस्माकं मनसि न गच्छति, वयम् अवगन्तुं न पारयामः, न शक्नुमः। तर्हि संस्कृतस्य एव एतत् माहात्म्यं यद्वशात् यद्बलेन हिंदी सर्वत्र प्रसरितुं शक्नोति। वस्तुतः संस्कृत भाषा यद्यपि अधुना
तथा तावता प्रमाणेन लोकभाषा नास्ति, परन्तु यावत्यः अपि लोकभाषाः सन्ति तावत्यः सर्वाः अपि रूपान्तरेण संस्कृतभाषाः एव सन्ति। संस्कृतभाषा एव एतासु भाषासु भाषाणां रूपेण सर्वत्र स्थिता वर्तते। अतः पश्यन्तु, यथा एकस्मै वस्तुने संस्कृतशब्दाः भिन्न भिन्न प्रान्तेषु विभिन्नाः प्रयुज्यन्ते। यथा यूनिवर्सिटी इत्यस्य कृते हिन्द्यां विश्वविद्यालयः भवति, मराठी भाषायां विद्यापीठः भवति, विद्यापीठं भवति, अथ च केरलेषु वयं शृणुमः सर्वकलाशाला इति भवति। तर्हि एकैव संस्कृतभाषा सर्वत्र एतस्य देवत्वम् एतदेव यत् भिन्न भिन्न रूपेण भिन्न भिन्न प्रान्तेषु तस्य स्थितत्वमस्ति। यथा यथा वैश्वीकरणं वर्धते तथा तथा किं भवति, बलवतां जनानां या भाषा अस्ति सा निर्बलानां जनानां भाषाः अधिकुरुते, तत्र अधिकारं करोति, न्यक्करोति, विलापयति, नाशयति च। एकः भाषाविद् वर्तते डेविड् क्रिस्टल्, तेन ग्रन्थः कश्चन लिखितः लैंग्वेज डेथ्स। तस्य अनुमानं यत् प्रतिसप्ताहं वैश्वीकरणबलात् एका भाषा म्रियते, संसारे प्रतिसप्ताहम् एका भाषा म्रियते। अस्माकं प्रान्तीय भाषाः अपि यदि तेषां वास्तविकं स्वरूपं नश्यति तदा आङ्ग्लभाषायां तेषां विलयः भविष्यति इति भाषा वैज्ञानिकानां भयमस्ति, अत्यन्तम् आशंका वर्तते। तर्हि अस्माभिः ज्ञातव्यं यत् अस्माकं भाषाणां वास्तविकं स्वरूपं किमस्ति। तासां भाषाणां वास्तविक स्वरूपं वर्तते तत्समता, संस्कृतसम्बद्धता वर्तते। तर्हि संस्कृतं न केवलं भारतीय भाषाणां प्रोन्नतौ अपितु तेषां स्थितये, तेषां जीवनाय अपि आवश्यकं वर्तते। यतः कस्याश्चित् भाषायाः नाशः अर्थात् तस्य अर्थः किं? तस्य अर्थः वर्तते मानवतया सहस्राधिकवर्षेभ्यः सञ्चितायाः संस्कृतिचेतनायाः नाशः, तेषां ये वाग्योगः सन्ति तेषां नाशः। भाषा वस्तुतः मनुष्यस्य वास्तविकं धनमस्ति। यदि भाषा नश्यति सांस्कृतिक औपनिवेशिकतायाः कारणात्, आङ्ग्लादिभाषाणां वशात्, तदा अस्माकं सर्वोत्कृष्टं धनं नश्यति। अस्माकं प्रान्तीयभाषाः अस्माकं धनरूपेण तिष्ठन्ति। अतः एव आवश्यकं वर्तते तेषां मूलस्वरूपस्य सुरक्षणाय। अथ च तेषां मूलस्वरूपस्य सुरक्षणं संस्कृतमाध्यमेनैव सम्भवति, न तु केनचित् भाषा बलेन। अथ च दैशिकं यदपि ज्ञानं वर्तते, यदपि अस्माकं नैतिकता, दार्शनिकता, दैशिकता वर्तते, तत्सर्वं संस्कृतनिष्ठा एव अस्ति। संस्कृतभाषा तान् परिपोषयति। ताः सर्वाः भाषाः तत् ज्ञानविज्ञान, दैशिकज्ञान, भारतीयज्ञानविज्ञान प्रदानबलेन ताः भाषाः समर्थयति, परिपोषयति। यथा अस्माकं प्रान्तीयभाषासु, कन्नडभाषायां यथा बङ्गभाषायां यदपि साहित्यं वर्तते, साहित्यशास्त्रं वर्तते अथवा दर्शनं वर्तते, सर्वं संस्कृत मार्गेणैव, संस्कृतद्वारा एव तत्र गतमस्ति। एतद् अस्माभिः सम्यक् ज्ञातव्यमेव। यदि भारतीयभाषासु भारतीयतायाः सुरक्षणम् अस्माकम् इष्टमस्ति, तदा संस्कृतेन सह तासां भाषाणां योजनम् अत्यन्तम् अनिवार्यमेव अस्ति। एवं भारतीयभाषाणां मूलस्वरूपस्य सुरक्षणार्थम् अथ च नवीनयुगस्य नवीनविकासजातेन ताः सर्वाः भाषाः योजयितुम्, अनुगुणयितुं, ताः समर्थयितुं स्रोतो भाषारूपेण संस्कृतस्य आवश्यकता नितरां जागर्ति एव इति अस्माकं मनीषा वर्तते। अस्माकं विचाराः सम्यक् श्रुताः भवद्भिः सश्रद्धं, तदर्थमहम् आभारभरान् प्रकटयामि। अथ च सर्वान् विदुषः ज्येष्ठान् पुनः प्रणम्य संयोजकवर्यान् प्रति अधुना
वयं गच्छामः। धन्यवादः, प्रणमामि। नायक धन्यवाद अर्पयामि श्रीमान बलराम शुक्ल महाभागाय। अधा श्रीमान महेश दत्त शर्मा महाभागः संस्कृत व्याकरणं तथा साहित्यशास्त्रे विशेषज्ञानेन शोभमानः महेश दत्त शर्मा महोदयः वाराणसीपुर्यां विद्याभ्यासं कृतवान्। नायक संस्कृत कार्यक्रमेषु लब्धयशेन प्रकाशमानः महोदयस्य निर्देशकत्वेन 25 विद्यार्थिनः PhD उपाधिं प्राप्तवन्तः। अस्य महोदयस्य 40 शोधपत्राणि प्रकाशितानि। पुराणेतिहास, धर्मशास्त्र, दर्शनशास्त्र, जैन साहित्येषु कृतभूरिपरिश्रमः अयं महाभागः। इदानीं प्रार्थयाम्यहं परिचर्चा भाषणं कुरु इति। श्रीमान महेश दत्त शर्मा महाभागः। ओम यां मेधां देवगणा पितरश्चोपासते तया मध्य मेधया अग्ने मेधाविनं कुरु। मान्याः संयोजक महोदयाः, डॉक्टर नारायण सुरेश बाबू महोदया, प्रवक्तारः डॉक्टर बलराम शुक्ल महोदयाः, उपस्थिताः सज्जनाः डॉक्टर मुरली मनोहर पाठक महाभागाः, अन्ये उपस्थिताः समादरणीय मान्या विद्वांसः, भवतः सर्वान् प्रणमामि। भवताम् अग्रे अहं भारतीय भाषांतर प्रोन्नतौ संस्कृतस्य भूमिकाम् इति विषयम् अधिकृत्य स्वकीयान् विचारान् लिखितरूपेण प्रस्तौमि। अवश्यं। विश्वस्य सर्वासु भाषासु संस्कृतभाषा प्राचीनतमा। अस्यां प्राप्तं वैदिकसाहित्यं सर्वतोभावेन प्राचीनतमम्। बृहत्तमं च महाभारतं नाम ज्ञानं महाकाव्यम्। आर्यभाषाणां वैदिकसंस्कृतं लौकिकसंस्कृतं च भेदद्वयं प्रमुखं वर्तते। संस्कृतं नाम दैवीवाग् अन्वाख्याता महर्षिभिः। सेयं भाषा देववाणी अमर भारती इति नाम्ना अपि प्रसिद्धा, लौकिकी दिव्या च। वैदिक भाषाया स्वरूपे परिवर्तनं न किमपि अपेक्षते। इयं वेदवाणी सर्वत्र व्यापिनी ब्रह्ममयी। वैदिक साहित्यादतिरिक्तं संस्कृते विद्यमानं सर्वं साहित्यं लौकिक संस्कृत साहित्यं कथ्यते। लौकिक संस्कृतस्य लिखिते वाग्व्यापारे च समानरूपेण विद्यते। धर्म दर्शन पुराण इतिहास काव्यालंकार नाट्य साहित्य आयुर्वेदादयो अनेके भेदा लौकिके संस्कृते विद्यमाना सन्ति। अस्य स्वरूप विषये प्रारम्भतो अद्यावधि अनेके विचारा आगता। असाधुताया साधुताया शब्दानां महता प्रबंधेन तर्केण च विचारा प्रकटीकृता सन्ति। शब्दापशब्द विवेचन प्रकारकाः ग्रन्था व्याकरण ग्रन्था कथ्यन्ते। इमान्येव ग्रन्थान् आधारीकृत्य भाषाशास्त्रं ज्ञान विज्ञानं वा जन्म लभते। भाषायां प्रारंभे सर्वत्र प्राकृतिकी स्थितिः आसीत्। प्रकृत्या वा जातं प्राप्तं स्थितं वा तत्सर्वं प्राकृतम् आसीत्। प्राकृतस्य स्वरूपं स्थिरं व्यवस्थितं च नासीत्। तत्स्वरूपम् अपभ्रंशत्वेन स्वीक्रियते विद्वद्भिः। व्याकरण महाभाष्ये कथनं विद्यते यत् एकैकस्य शब्दस्य बहवो अपभ्रंशाः। गौरित्यस्य शब्दस्य गावी, गोणी, गोता, गोपोतलिका इत्येमादयः अनेके अपभ्रंशा। चतुष्टयी शब्दानां प्रवृत्तिर्भवति। जातिशब्दा, गुणशब्दा, क्रियाशब्दा, यदृच्छात्मकाश्च। एतेषु शब्देषु दित्तडवित्थादय शब्दा यदृच्छात्मका सन्ति। एवमेव साम्प्रतं लोके दृश्यते। रामचन्द्रस्य, कृष्णस्य, लक्ष्मणस्य कृते रामचन्दा, रामचन्दर, रमुआ, किशना, लक्ष्मणा, लखना इत्येवं प्रकाराः
अपभ्रंश शब्दाः दृश्यन्ते विभ्रन्ते च। टिल्लु पिल्लु छोटू मोटू सिट्टू पिट्टू डित्थडवित्थादय इत्येवं शब्दाः दृश्यात्मकाः अपभ्रंश शब्दाः एव। एतेषां सर्वेषां शब्दानाम् आधारभूमि संस्कृतभाषा। तस्यां भाषायां प्रतिष्ठितं वाङ्मयम् अस्ति इति सर्वथा निश्चितम्। एषैव स्थितिर्भारतीय आर्यभाषाणां दाक्षिणात्यभाषाणां च विद्यते। तां वाचं विब्रवन्तो जना बहुप्रकारेण आत्ममानिनः सन्ति। तेन सहन्ते अन्यस्य वचनं कथनं वा हस्ताहस्त्यं दण्डादण्ड्यं मुष्टामुष्टिं वा कुर्वन्तो अन्योन्यं केशेषु गृहीत्वा न ते सहन्ते परस्परं विवदन्ते अन्येभ्यः क्रुध्यन्ति न सहन्ति अन्यस्य वचस्ते असहिष्णुः सन्ति। परं संस्कृतभाषा अस्य प्रश्नस्य समाधानं कर्तुं क्षमते। अनया भाषया अस्या साहित्येन च सह नास्ति कोऽपि भेदः। सर्वे संस्कृतानुरागिणः सन्ति। प्रान्तेषु भवन्तु भाषाणां स्थितिः भिन्ना। क्वचित् भवेत् हिंदी भाषा, क्वचित् भवेत् बिहारी मागधी मगही भाषा, अवधी भाषा, भोजपुरी भाषा, सौरसेनी, क्वचित् भवेत् राजस्थानी भवेत्, पंचनदीया भाषा भवेत्, दाक्षिणात्या भाषा भवेत् वा। अहं ब्रवीमि भारतीय भाषान्तर प्रोन्नतौ संस्कृतं महतीं भूमिकां वोढुं क्षमते। गंगा जलधारावत् संस्कृतमेव सर्वा भाषा पुनाति। सर्वेषां जनानां विद्रोहकारिणीं पिपासां भाषान्तरेण उपायेन समीकर्तुं सामर्थ्यम्। अथ च अपि च इदमपि द्रष्टुं शक्यते सर्वेषां पदार्थानां वस्तूनां वा उत्पत्ति विनाशस्य कारणकार्यसम्बन्धेन प्रमाणीकर्तुं साध्यते। कालोऽयं विज्ञानकालत्वेन स्वीक्रियते। परं संस्कृतस्य व्याकरणपरम्परायाम् एषा विज्ञानरूपा विचारपद्धतिः पूर्वमेव निर्दिष्टा आसीत्। समाजे सर्वैव प्राणिवर्गः आन्तरिकैः गुणैः भावैर्वा सजातीयतां प्रदर्शयन् समानुगुणशालिनं प्राणिनम् उपसर्पति। यथा स्थानीयतमः इति सूत्रभाष्ये कथयति आचार्य पतञ्जलिः। अचेतनेष्वपि तद्यथा लोष्टः क्षिप्तो वायुवेगं गत्वा नैव तिरेग गच्छति नोर्ध्वम् आरोहति। पृथिवीविकारः पृथिवीमेव गच्छत् आन्तर्यतः। तथा या एता आन्तरिक्षः सूक्ष्मा आपस् तासां विकारो धूमः। स धूमः आकाशदेशे निवाते नैव तिरेग गच्छति नावाग् अवरोहति। अविकारो अपैव गच्छति आन्तर्यतः। तथा ज्योतिषो विकारः अर्चि राकाशदेशे निवाते सुप्रज्वलितो नैव तिरेग गच्छति नावाग् अवरोहति। ज्योतिषो विकारो ज्योतिरेव गच्छति आन्तर्यतः। महाभाष्ये पाणिनिसूत्रे प्रथमे अध्याये इदं व्याख्यानम्। अधुना अहर्निशं देवालयेषु धर्मशालासु सामाजिकोत्सवेषु राजनीति प्रसंगेषु कथावाचकाः धर्मोपदेशकाः मोक्षसाधकाः ज्ञानिनो वैरागिणः सन्यासिनः संसाराद् विरता संसारेण बद्धा वा प्रशंसका निंदका निर्गुणा पक्षधरा सगुण पक्षधरा सर्वे जना शासका मंत्रिणो अधिकारिणो वा स्वाभिमत पुष्टेः संस्कृतोद्धरणं मंत्रं नीतिवचनं वा उच्चारयन्ति उद्धरन्ति स्वमत पुष्टे। संस्कृत विषये तु ते समानभावाः। अतः भारतीय भाषांतर प्रोन्नतौ संस्कृत ज्ञानं सततम् अपेक्षते। अस्यां भाषायां सर्वान् जनान् तथा सूत्थने सामर्थ्यं विद्यते इत्यस्य मे विश्वासः। अन्यच्च यदा वयं सर्वे जनाः स्वमतभेदं विरमय्य यदि परस्परं साहाय्यं कुर्वन्तः परस्परं सहन्तः यदि भाषान्तरेण वैमनस्यं समाधातुं
प्रयत्नं कुर्मः तर्हि एषा भाषा स्वरूपा मानसिकी विषमे स्थिति सर्वथा शांता भविष्यति एष मे विश्वासः। अयम् एव दृढविश्वासः। एवं प्रकारेण भाषा भारतीय भाषान्तरेण एव सर्वाः समस्याः समाधातुं बोढुं शमयितुं सहन्ते शमयितुं शक्यन्ते नान्यः कोऽपि पन्था साम्प्रतं दर्श्यते। वयं परस्परं केशाकेशै परस्परं दर्शयन्तः जीवनं यापयामः। न एषा अशान्ति भवेत्। परेषां प्रतिकूलं न समाचरेत्। संगच्छध्वं संवदध्वं सत्यं वद धर्मं च रह स्वाध्याय न प्रमतः। एषा अस्माकं धारणा। आचारे एव परमः धर्मः। आचारात् परं धर्मः कोऽपि नास्ति। सर्वे वयं समानाः। एकं सत् विप्रा बहुधा वदन्ति। यदि इत्येवं प्रकारेण वयं सर्वे समानाः तदेव इयं भाषा देवी वाक् इति अन्वर्थं भजितुं शक्यते। नान्यथा अन्वर्थ की एषा भाषा देवी वाक् ब्रह्ममयी वाक् ब्रह्ममयो अयं वेदः अयं मे तात्पर्यः। वयं सर्वे भगवतः एव बालकाः सन्ति। तस्मिन् एकस्मिन् एव परिवारे संसारे अस्मिन् वसामः। तस्मात् एकभावेव एक एव परस्परं स्नेहयाम। स्नेहेनैव सर्वान् अस्मान् परस्परि स्नेहेन बद्धा सन्तः एव जीवनं यापयामः इति अहं सर्वान् निवेदयामि। नैक धन्यवादान् अर्पयामि श्रीमान् महेश दत्त शर्मा महाभागाय। अधा श्रीमान् मुरली मनोहर पाठक महोदय वेद वैदिक दर्शन साहित्य शास्त्रेषु कृतभूरि परिश्रमः अयं महाभागः। ऋग्वेदीय दर्शन एवं प्रमुख दार्शनिक सूक्त इति एकः ग्रन्थः, चतुष्टयी इति एकः संपादक ग्रन्थः इत्यादि नैक ग्रन्थाः अनेन महोदयेन प्रकाशिताः। हिंदी संस्कृत अंग्रेजी भाषासु निपुणः अयं महोदयः 30 संगोष्ठीषु विशेषज्ञरूपेण संस्कृत सेवा कृतवान्। अस्य महोदयस्य संस्कृत सेवा कारणेन विक्रम कालिदास पारितोषिकेन, स्वामी प्रणवानंद दर्शन पुरस्कारेण, विश्व हिंदी गौरव सम्मानेन, संस्कृत महामहोपाध्याय उपाधिना उद्घोषितः अयं महाभागः। सम्प्रति महाभागः गोरखपुर विश्वविद्यालये संस्कृत विभागे आचार्यः अध्यक्षः च अस्ति। इदानीं प्रार्थयाम्यहं परिचर्चा भाषणं करोतु। श्रीमान् मुरली मनोहर। नमस्कारः। मम ध्वनि श्रूयते वा भवद्भिः? सम्यक् श्रूयते मम ध्वनिः? सम्यक् श्रूयते। अज्ञानतिमिरान्धस्य ज्ञानाय जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। वंशी विभूषितकरान्नवनीरदाभात् पीताम्बरादरुणबिम्बफलाधरोष्ठात् पूर्णेन्दुसुन्दरमुखादरविन्दनेत्रात् कृष्णात् परं किमपि तत्त्वमहं न जाने। कृष्णात् परं किमपि तत्त्वमहं न जाने। साहित्य अकादमी पक्षतः समायोज्यमानायाम् अस्यां भारतीय भाषांतर प्रोन्नतौ संस्कृतस्य भूमिकेति विषयमाश्रित्य प्रचलितायां परिचर्चायां समुपस्थिताः
ज्ञानवयो वृद्धाः आचार्य प्रवराः महेश दत्त शर्मा महाभागाः युवानः प्रौढ़ाः युवानोऽपि प्रौढ़ाः विद्वांसः वैयाकरणाः भाषाशास्त्रिणः आयुष्मन्तः बलराम शुक्ल मम प्रेष्ठाः बलराम शुक्ल महाभागाः अस्याः परिचर्चायाः संयोजकाः श्री सुरेश बाबू महोदयाः अन्ये च ये विविधैः माध्यमैः अत्र संयुज्य शृण्वन्ति। मत्पूर्वं वक्तृद्वयेन संस्कृतस्य विविधान् पक्षान् आश्रित्य विविधाः पक्षाः एतस्याः कथं संस्कृतम् अन्याः भाषाः उपकुरुते, कथं अन्यासां भाषाणां प्रोन्नतिः उन्नतिः विकासः स्थितिः वा संस्कृत माध्यमेन भवितुं शक्नोति इति सर्वं खलु स्वरूपं प्रथमं तावत् बलराम शुक्ल महोदयेन प्रादर्शि, अनन्तरं च ये के अवशिष्टाः विषयाः आसन् ते सर्वे तत्र भवता शर्मा महाभागेन प्रतिपादिताः। मन्ये मत्कृते किञ्चिदपि अवशिष्टं न वर्तते, किञ्चित् उच्यत एव इति वच्मि। मान्याः जानन्त्येव भवन्तः सर्वे यत् संस्कृतं खलु समेषां भारतीयार्यभाषाणां मूलस्रोतो वर्तते। तत्र एकः विचारः मनः समायाति। सर्वे जानन्त्यपि यत् इयं संस्कृत भाषा विश्वस्य प्राचीनतमा भाषेति। वस्तुतः सृष्ट्यारम्भकालादेव सृष्ट्या सहैव इयमपि भाषा प्रकाशं प्राप्ता। अतः यथा यादृशश्च भगवान् तथैव तस्य तादृशीयं भाषापि परिवर्तते। यतो हि वेदाः चिरन्तनाः शाश्वताः नित्याः शब्दोऽपि नित्यः। अतः केवलं वेदस्य प्रकाशो भवति न तुत्पत्तिर्भवति। आधुनिक वैज्ञानिकाः यद्यपि कथयन्ति कालनिर्धारणं कुर्वन्ति, किन्तु वयं ये खलु पारम्परिकाः विद्यार्थिनः विद्वांसश्च स्मः, वयं सर्वे एतदेव स्वीकुर्मः यत् वेदाः नित्याः सन्ति। तत्र वेदानां नित्यत्वे सति किञ्चित् प्रकारकोऽपि विकारः तत्र भवितुं नार्हति। अतः वैदिकी भाषा स्थिरा भाषा भवति। तदनन्तरं वैदिक भाषातः एव या भाषा प्रचलिता भूत् सा भाषा शब्देन व्यवहृता आसीत्। पाणिनिनापि भाषा शब्दस्य प्रयोगो विहितः, यास्क महोदयेनापि भाषा शब्दस्य प्रयोगो विहितः, एवमेव पतञ्जलिनापि भाषा शब्दस्य सैव व्यवहारः संस्कृत भाषायाः कृते या वैदिकेतर भाषा आसीत् वर्तते कृतः वर्तते। स स्वयमेव दोराह्वाने प्लुतत्वं पाणिनिर्वक्ति, एवमेव प्रत्यभिवादने प्लुतत्वं। तत्र यदि संस्कृत भाषायाः प्रयोगः लोके न भवति स्म तर्हि आह्वाने दोराह्वाने वा प्लुतस्य प्रयोगः क्रियताम् इति कथं तर्हि निर्देशो भवितुमर्हति। अतः पाणिनिकाले, यास्ककाले, पतञ्जलिकाले च संस्कृत भाषा सार्वजनीना भाषा लोकव्यवहारिकी भाषा आसीत् इति निश्चप्रचं ब्रूमः। एवमेव अनन्तरं या भाषा व्याकरणादिभिः परिपुष्टा जाता सा पुनः स्थिरत्वं प्राप्ता। ततश्च अन्याः भाषाः निर्गता याः खलु संस्कृतम् आश्रित्यैव अवतिष्ठन्ते स्म। अतः सा यथा वैदिकं संस्कृतं स्थिरमासीत् तथैव अवान्तरकालीनं पाणिनीय कालादारभ्य यत् संस्कृतम् आसीत् तदपि स्थिरमेव जातं। किन्तु ततः अन्य प्रकारकस्य कस्यचन संस्कृतस्य प्रयोगो विहितः यः खलु लौकिको भूत्, यस्य प्रयोगः लोकाः कुर्वन्ति स्म। अतः एतान् सर्वान् वादान् मनसि कृत्य विचारयामश्चेत् स्फुटं ज्ञायते यत् सर्वाः खलु भारतीय भाषाः स्वकीय अस्तित्व सिद्धये न केवलं संस्कृतमेव आश्रित्य अवतिष्ठन्ते। विना संस्कृतं ताः सर्वाः
जीवितुमपि न शक्नुवन्ति का कथा प्रोन्नतेः। तर्हि एतादृशी स्थितिः यदि अस्माकं पुरतो वर्तते तर्हि का एषा जिजीविषा वर्तते संस्कृते, यया जिजीविषया संस्कृतं यथा वैदिक काले आसीत् तथैव प्रसरति तमाम् इदानीमपि। तत्र कः किं प्राणतत्त्वं तस्मिन् वर्तते इति विचारम् इति अस्माभिः विचारः कर्तव्यः। मन्ये बहुविचारे कृते सिद्ध्यति, सुस्पष्टं सिद्ध्यति, निश्चितप्रजं वक्तुं शक्यते यत् संस्कृतस्य यत् व्याकरणं वर्तते तेन व्याकरणेनैव संस्कृतं दृढमूलं वर्तते। या काच भाषा दृढमूला भवितुमर्हति तया व्याकरणस्य आश्रयः अवश्यमेव करणीयः स्यात्। कस्य व्याकरणस्य आश्रयः करणीयः स्यात्? संस्कृताधारित व्याकरणस्य आश्रयः करणीयः स्यात्। यतोहि जानन्ति भवन्तः प्राकृतं संस्कृतानिर्गतं, पाली भाषा अपभ्रंशादयः सर्वाः भाषाः संस्कृतानिर्गताः सन्ति। न केवलम् एताः भाषाः एव अपितु उपभाषाः याः सन्ति, या बोलीरूपेण लोके कथ्यन्ते ताः अपि संस्कृताश्रिताः एव सन्ति। एवमेव दक्षिण भारतीयाः या भाषा तेलुगु वा वर्तते, मलयालम वा वर्तते, कन्नड़ वा वर्तते, ताः सर्वाः महाराष्ट्री वा वर्तते, असमी वा वर्तते, बंगाली वा वर्तते, उड़िया वा वर्तते, एताः सर्वाः भाषाः संस्कृतमेव आश्रयन्ते। यतोहि तत्र क्वचित् 60% शब्दाः संस्कृतस्य वर्तन्ते, क्वचित् 80% शब्दाः अपि तत्र संस्कृत भाषायाः वर्तन्ते। क्वचित् मूलानि पूर्णानि सकलानि वाक्यानि तथैव उपलभ्यन्ते यथा संस्कृते तानि वाक्यानि सन्ति। अतः संस्कृतस्य किं वैशिष्ट्यमासीत् यत् संस्कृतं खलु स्वेन सहैव अन्याः अपि भाषाः पोषयति स्म, वर्धते स्म। संस्कृते उपनिवेशवादो नासीत्। यथा आङ्ग्लभाषायाम् आङ्ग्ले औपनिवेशवादो वर्तते, आङ्ग्लभाषा कथम् अपि नेच्छति यत् अन्या कापि भाषा प्रसरेत्, अन्यायाः कस्याश्चन भाषायाः तादृशी उन्नतिर्भवेत्। किन्तु संस्कृतं सदैव सर्वाः अन्याः भाषाः पोषयन्ती वर्तते। अतएव ताः सर्वाः भाषाः संस्कृतं स्वीकुर्वन्ति, संस्कृतं जानन्ति, संस्कृतस्य व्यवहारं कुर्वन्ति। एवमेव तत्र अवधी भाषा वर्तते, तत्र भोजपुरी भाषा वर्तते, एताः अपि भाषाः संस्कृतस्य ऋणिन्यः सन्ति। तत्र संस्कृतस्य अधमानतां ते स्वीकुर्वन्ति। यतोहि तत्र मन्ये एकं शब्दं तावत् स्थापयामि। तत्र तेलुगु भाषायां अस्माकं संस्कृते रामः भवति, सुनिश्चितं पदं रामः इति भवति। तेलुगु भाषायां तत्र रामरु वर्तते। रामरु वयं जानीमः यत् राम इति प्रातिपदिकं वर्तते, तत्र सुप्रत्ययः आयाति, तत्र ससुरोः इति रु भवति, पुनः रुत्वस्थित उकारस्य लोपो भवति। किन्तु रामरु इति अस्मिन् रूपे एव तेलुगु भाषायां रामरु आ रहा है, रामरु आगच्छति। वयं वदामः रामः आगच्छति। एतादृशं साम्यम्, इदं केवलं साम्यं नास्ति, अपितु पोषकत्व शैली यत्र वर्तते। जानन्तु भवन्तः सर्वे यत् यदा प्राकृतं पाली अन्याश्च भाषाः ह्रासपथे आगताः तदा तर्हि तासां भाषाविद्भिः संस्कृत समानं व्याकरणं निर्मितम्। तत्र हेमचन्द्रादीनां नाम ग्रहीतुं शक्यते। तेषां प्रयत्नेन एताः सर्वाः भाषाः सुरक्षिता, पुनः सुरक्षिताः जाताः। पश्यन्तु भवन्तः संस्कृतस्य यानि नाटकानि सन्ति तत्र 60% भागः ये अन्यात् ये खलु बहुपठिताः जनाः न सन्ति ते पाली भाषायाः प्रयोगं कुर्वन्ति, अथ च प्राकृत भाषायाः प्रयोगं कुर्वन्ति। पाली भाषा विज्ञाः कथयन्ति अमियं पाहुड कम्पं पढ़िहुं सोढुं जडे जानन्ति कामस्य तत् तन्तिं कथं ते कहं न लज्जन्ते। अमारकं वर्तते प्राकृते। अतः प्राकृत काव्यं संस्कृते लोके स्वीकृतमासीत्, किन्तु तस्य प्राकृतस्य पोषणं, रक्षणं, समृद्धिः सर्वमपि संस्कृतेन सदैव कृतमासीत्। अतः ताः सर्वाः भाषाः संस्कृतस्य आनयनं भजन्ति।
एकं किञ्चन उदाहरणं दातुमिच्छामि। समयो नास्ति, समयः मन्ये अतिक्रान्तः, तथापि समापनं कुरु महोदयः। निमेषद्वये पूर्ति नेतुमिच्छामि। तत्र तेलुगु कविः वाग्मेर् पोतन्न आसीत्। तस्य वाक्यानि कानिचन पश्यन्तु भवन्तः। एवं प्रतीयते केवलं संस्कृतमेव साक्षात् आयाति। ते कथयन्ति मंदार मकरंद माधुर्य मूलदेस्तु मधुपंबु रोवने मदन मुलकु निर्मल मंदाकिनी बीच कल दृगुरायं च जनुने तरंगिणुलकु एवमेव ललित रसाल पल्लव खादियै चोकु कोइल सेकने कुटज मुलकु पूर्णेन्दु चंद्रिका स्फुरित चकोरकम। एतानि वाक्यानि संस्कृतस्य साक्षात् सन्ति। एवमेव अस्मि भाषायाः एकम् उदाहरणं दातुमिच्छामि। तत्र भवति पदं नमो गोपरूपी मेघश्याम समतनु, नमो गोपरूपी मेघश्याम समतनु गावे पीत, गावे इत्यस्य गात्रे, गावे इत्यस्य अर्थः गात्रे, गावे पीत वस्त्र हाते सिंगा, हाते हस्तयोः सिंगा वेणु काणत गुंजार थोक कणयोः, काणत इत्यस्य काण कणयोः गुज्जार थोक गुंज पुष्प गुच्छः माथे मोरापाति मस्तके मयूर पिच्छं वर्तते। तत्र एतस्य साम्यं श्रीमद्भागवतस्य इदं पद्यं कर्तुम् अद्य श्रीकृष्णस्य जन्मदिनं वर्तते। अतः तत् भागवतीयं पद्यं यत् अनुस्मारकं वर्तते पद्यस्य तस्य प्रस्तुतुमिच्छामि। तत् पद्यं वर्तते साक्षादेव ततः एव आनीतम् इदं पद्यं। वरहापीडं नटवरवपुः कर्णयो कर्णिकारं विवृतवासः कनक कपिशं वैजयन्तीं च मालां रन्ध्रान् वेणो रधर सुधया पूरयन् गोपवृन्दैर्वृन्दारण्यं स्वपदरमणं प्राविशद्गीतकीर्तिः। अनेनैव पद्येन मत् वाक्यपूर्तिं विधाय विरमितुमिच्छामि। अत्र स्थितेभ्यः सर्वेभ्यः भवद्भ्यः भूयो भूयो धन्यवाद वचांसि तित्सन् विरमामि इति क्षं। जयतु संस्कृतं, जयतु भारतं। नमो नमः। नैक धन्यवादान् प्रयामि श्रीमान् मुरली मनोहर पाठक महाभागाय। साहित्य अकादम्याः परमादरणीय सचिव महोदयः डॉक्टर के श्रीनिवासराव जी की पक्षतः च भवद्भ्यः सर्वेभ्यः पुनरेकवारं धन्यवादान् अर्पयामि। अस्मिन् कोरोना संकटमारेः संकटकाले अन्ते एव वक्तुं शक्नोमि यत् सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। शान्ति शान्ति।